नमो नमः। मम नाम आफिया अस्ति। अहम् अष्टमी कक्षायां पठामि। अहं संस्कृतनीतिश्लोकान् गायामि। येषां न विद्यां न तपो न दानं, ज्ञानं न शीलं न गुणो न धर्मः, ते मृत्युलोके भुवि भारभूतां मनुष्यरूपेण मृगाश्चरन्ति। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितं, मूढै पाषाणखण्डेषु रत्नसंज्ञा विधीयते। सत्येन पृथ्वी धार्यते, सत्येन रवि तप्ते, सत्येन वहति वायुश्च, सर्वं सत्यं प्रतिष्ठते। नास्ति विद्या समं चक्षु, नास्ति सत्यं समतपः, नास्ति रागं समं दुःखं, नास्ति त्यागं समं सुखम्। उद्यमेन हि सिद्ध्यन्ते कार्याणि न मनोरथे, न हि सुक्तस्य सिद्धस्य प्रविशन्ति मुखे मृधा। विद्या ददाति विनयं, विनयात् याति पात्रतां, पात्रोत्तात् धनं प्राप्नोति, धनात् धर्मं ततः सुखम्। आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः, नास्ति उद्यम समो बन्धु, कृत्वा यं न अवसीदते। धन्यवाद।